श्रीहरये नमः। दशमस्कन्धः अतः षष्ठोऽध्यायः। श्रीशुक उवाच नन्दः पतिर्वचः शौरेः न मृषेति विचिन्तयन् हरिं जगाम शरणम् उत्पातागमशङ्कितः। श्रीहरये नमः। नन्दः पतिवचः शौरेः न मृषेति विचिन्तयन् हरिं जगाम शरणम् उत्पातागमशङ्कितः। कंसेन प्रहिता घोरा पूतना बालगातिनी शिशुंश्चचार निघ्नन्ति पुरग्रामव्रजादिषु न यत्र श्रवणादीनि रक्षोघ्नानि स्वकर्मसु कुर्वन्ति सात्वतां भर्तुः यातु धान्यश्च तत्र हि सा केचर्ये गतोपेत्य पूतनानन्दगोकुलं योषित्वा माययात्मानं प्राविशत्कामचारिणी तां केशबन्धौ व्यतिशक्तमल्लिकां बृहन्नितम्बस्तनकृच्छ्रमध्यमां सुवाससंकम्पितकर्णभूषणत्विषोल्लसत्कुन्तलमण्डिताननां वल्गुस्मितापाङ्गविसर्गवीक्षितैः मनोहरन्तीं वनितां व्रजौकसाम् अमं सताम्बोजकरेण रूपिणीं गोप्यश्रियं द्रष्टुमिवागतां पतिं बालग्रहस्तत्र विचिन्वती शिशून् यदृच्छयानन्दगृहे सदन्तकं बालं प्रतिच्छन्ननिजोरुतेजसं ददर्श तल्पेऽग्निमिवाहितं वसी विबुध्यतां बालकमारिकाग्रहं चराचरात्मा स निमीलिते क्षणः अनन्तमारोपयदङ्गमन्तकं यतोरगं सुप्तमबुद्धिरज्जुदीः तां तीक्ष्णचित्तामतिवामचेष्टितां वीक्ष्यान्तराकोशपरिच्छदोऽसिवत् वरस्त्रियं तत्प्रभया च दर्शिते निरीक्षमाणे जननी ह्यतिष्ठतां तस्मिन् स्तनं दुर्जरवीर्यमुल्बनं घोराङ्कमादाय शिशोर्ददावत गाढं कराभ्यां भगवान् प्रपीड्य तत् प्राणैः समं रोषसमन्वितोऽपिबत् सा मुञ्चालमिति प्रभाषिणी निष्पीड्यमाना किल जीवमर्मणि विवृत्य नेत्रे चरणौ भुजौ मुहुः प्रस्विन्नगात्राक्षिपतिरुरोदः तस्यास्वनेनादिगभीररंहसा साद्रिर्महीद्यौश्च चचालसग्रहा रसादिशश्च प्रतिनेदिरे जनाः पेतुक्षितौ वज्रनिपातशङ्कया निशाचरीतं व्यतितस्तनाव्यसुः व्यादाय केशांश्चरणौ भुजावपि प्रसार्य गोष्ठे निजरूपमास्थिता वज्राहतो वृत्र इवापतन् नृप पतमानोऽपि तद्देहः त्रिगव्यूत्यन्तरद्रुमान् चूर्णयामास राजेन्द्र महदासीत् तदद्भुतम् येषामात्रोग्रदं शास्यं गिरिकन्दरनासिकं गण्डशैलस्तनं रौद्रं प्रकीर्णारुणमूर्धजम् अन्धकूपगभीराक्षं पुलिनारोहभीषणं बद्धसेतो भुजोर्वङ्ग्री शून्यतोय हृदोदरो सन्तत्र सुस्मतद्वीक्ष्य गोपा गोभ्यः कळेवरं पूर्वं तु तन्निस्वनिता भिन्नहृत्कर्णमस्तकाः बालं च तस्या उरसि क्रीडन्तमकुतो भयं गोभ्यस्तूर्णं समभ्येत्य जगृहुर्जातसम्भ्रमाः यशोदारोहिणीभ्यां ताः समं बालस्य सर्वतः रक्षां विदधिरे सम्यग् गोपुच्छ भ्रमणादिभिः गोमूत्रेण स्नापयित्वा पुनर्गोरजसार्भकं रक्षां चक्रुश्च शकृता द्वादशाङ्गेषु नामभिः गोभ्यः संस्पृष्टसलिला अङ्गेषु करयोः पृथक् न्यस्यात्मन्यतबालस्य बीजन्यासमकुर्वत अव्यादजोङ्घ्रिमणिमांस्तव जान्वतोरु यज्ञोच्युतः कटितटं जठरं हयास्यः हृत्केशवस्त्वदुर ईश इनस्तु कण्ठं विष्णुर्भुजं मुखमुरुक्रम ईश्वरः चक्रघ्रद सहगतो हरिरस्तु पश्चात्
त्वत्पार्श्वयोर्धनुरसी मधुहाजनश्च कोणेषु शङ्खवुरुहाय उपर्युपेन्द्रः तार्क्ष्यः क्षितौ हलधरः पुरुषः समन्तात् इन्द्रियाणि हृषीकेशः प्राणान्नारायणोऽवतु श्वेतद्वीपपतिश्चित्तं मनोयोगेश्वरोऽवतु पृश्निगर्भस्तु ते बुद्धिम् आत्मानं भगवान् परः क्रीडन्तं पातु गोविन्दः शयानं पातु माधवः रजन्तमव्याद्वैकुण्ठ आसीनं त्वां श्रियः पतिः भुञ्जानं यज्ञभुक् पातु सर्वग्रहभयङ्करः डाकिन्यो यातु धान्यश्च कूष्माण्डायैर्भगग्रहाः भूतप्रेतपिशाचाश्च यक्षरक्षो विनायकाः कोटरा रेवती ज्येष्ठा पूतना मातृकादयः उन्मादाये ह्यपस्मारा देहप्राणेन्द्रियदृगः स्वप्नदृष्टा महोत्पाता वृद्धबालग्रहाश्च ये सर्वे नश्यन्तु ते विष्णोः नामग्रहणभीरवः श्रीशुक उवाच इति प्रणयबद्धाभिः गोपीभिः कृतरक्षणं पाययित्वा माता संन्यवेशयदात्मजं तावन्नन्दादयो गोपा मथुराया व्रजं गताः विलोक्य पूतनादेहं बभूवुरतिविस्मिताः नूनं बदर्षिः सञ्जातो योगेशो वासमाससः स एव दृष्टो ह्युत्पातो यदाहानकदुन्दुभिः कळेवरं परशुभिः चित्वा तत्ते व्रजौकसः दूरे क्षिप्त्वा वयवशो न्यदहन् काष्ठधिष्ठितं दह्यमानस्य देहस्य धूमश्चा गुरुसौरभः उत्थितः कृष्णनिर्भुक्तः सबद्याहत पाप्मनः पूतनालोकबालग्नि राक्षसी रुधिराशना जिगांसयापि हरये स्तनं दत्त्वापसद्गतिं किं पुनः श्रद्धया भक्त्या कृष्णाय परमात्मने यच्छन् प्रियतमं किं नो रक्तास्तन्मातरो यथा पद्भ्यां भक्तहृतिस्ताभ्यां वन्द्याभ्यां लोकवन्दितैः अङ्गं यस्याः समाक्रम्य भगवान् अपि भत्स्तनं यातु दान्यपि सा स्वर्गम् अवाप जननी गतिं कृष्णभुक्तस्तनक्षीराः किमु गावो नु मातरः पयांसि यासामपि भत् पुत्रस्नेहस्नुतान्यलं भगवान् देवकीपुत्रः कैवल्याद्यखिलप्रदः तासामविरतं कृष्णे कुर्वतीनां सुते क्षणं नः पुनः कल्पते राजन् संसारोज्ञानसम्भवः कटधूमस्य सौरभ्यम् अवग्राय व्रजौकसः किमिदं कुत एवेति वदन्तो व्रजमाययुः ते तत्र वर्णितं गोपैः पूतनागमनादिकं श्रुत्वा तन्निधनं स्वस्ति शिशोश्चासन् सुविस्मिताः नन्दस्वपुत्रमादाय प्रेत्यागतमुदारदीः मूर्ध्न्युपाग्राय परमां मुदं लेभे कुरुद्वः य एतत्पूतना मोक्षं कृष्णस्यार्भकमद्भुतं शृणुयात् श्रद्धयामर्त्यो गोविन्दे लभते रतिं य एतत्पूतना मोक्षं कृष्णस्यार्भकमद्भुतं शृणुयात् श्रद्धयामर्त्यो गोविन्दे लभते रतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे षष्ठोऽध्यायः। श्रीहरये नमः।